देवी नारायणीयम्। ॐ ॐ ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। अम्मे नारायण देवी नारायण लक्ष्मी नारायण भद्रे नारायण। अम्मे नारायण देवी नारायण लक्ष्मी नारायण भद्रे नारायण। अम्मे नारायण देवी नारायण लक्ष्मी नारायण भद्रे नारायण। श्रुति स्मृति पुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं। भारती करुणापात्रं भारती पदभूषणं भारती पदमारूढं भारती तीर्थमाश्रये। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। देवी नारायणीयं परमं पवित्रं दुर्गादेवीं शरणमहं प्रपद्ये। देवी नारायणीयं परमं पवित्रं दुर्गादेवीं शरणमहं प्रपद्ये। देवी नारायणीयं परमं पवित्रं दुर्गादेवीं शरणमहं प्रपद्ये। सर्वचैतन्यरूपां ताम् आद्यां विद्यां च धीमहि बुद्धिं यो नः प्रचोदयात्। कंसस्योद्धामवृत्तेः कलुषितमनसः सोदरी पुत्रहन्तोर्हस्तात् उत्पत्त्यवान्दीं दिवि विबुधनुतां कोटिसूर्यप्रकाशां कारुण्यालोलनेत्रां मृदुकसितमुखीं मध्यदेशस्थितां तां दुर्गां देवीं प्रपद्ये शरणमहमिह प्रेयसे श्रेयसे च। कंसस्योद्धामवृत्तेः कलुषितमनसः सोदरी पुत्रहन्तोर्हस्तात् उत्पत्त्यवान्दीं दिवि विबुधनुतां कोटिसूर्यप्रकाशां कारुण्यालोलनेत्रां मृदुहसितमुखीं मध्यदेशस्थितां तां दुर्गां देवीं प्रपद्ये शरणमहमिह प्रेयसे श्रेयसे च। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। देवी नारायणीयं दशकं 1 देवी महिमा। यस्मिन्निदं यतैदं यदिदं यदस्मात् उत्तीर्णरूपमभिपश्यति यत्समस्तं नो दृश्यते च वचसा मनसश्च दूरे यद्भाति चादिमहसे प्रणमामि तस्मै। न स्त्री पुमान् न सुरदैत्य नरादयो न क्लीबं न भूतमपि कर्म गुणादयश्च भूमं स्वमेव सदनाद्य विकार्यनन्तं सर्वं त्वया जगदिदं विततं विभाति। रूपं न तेऽपि बहुरूपभृदात् शक्तिः नाट्यं तनोषि नटवत् खलु विश्वरङ्गे। वर्षाणि ते सरसनाट्यकलाविलीनाः भक्ता अहो सहृदया क्षणवन्नयन्ति। रूपानुसारि खलु नाम ततो बुधैस्त्वं देवीति देव इति चासि निगद्यमाना। देव्यां त्वयीर्यस उमा कमलाथ वाग्वा देवे तु षण्मुख उमापतिरच्युतो वा। त्वं ब्रह्मशक्तिरपि दातृरमेश रुद्रैः ब्रह्माण्डसर्गपरिपालन संहृतिश्च राज्ञीव कारयसि सुभ्रू निजाज्ञयैव भक्तेष्वनन्यशरणेषु कृपावती च। माता करोति तनयस्य कृते शुभानि कर्माणि तस्य पतने वृषमेति दुःखं। वृद्धौ सुखं च तव कर्म ननापि दुःखं त्वं ह्येव कर्म फलदा जगतां विधात्री। सर्वत्र वर्षसि दयामत एव वृष्ट्या सिक्तः सुबीज इव वृद्धिमुपैति भक्तः। दुर्बीजवद्व्रजति नाशमभक्तः
मुक्त एव त्वं निर्गृणाण विषमा न च लोकमातः सर्वोपरीश्वरि विभाति सुधा समुद्रक तन्मध्यतः परिवृते विविधैः सुदुर्गैः चत्रायिते त्रिजगतां भवति मणिद्वीपाख्ये शिवे निजपदे हसिताननास्ते यस्ते पुमानभिददाति महत्त्वमुच्चैः यो नाम गायति शृणोति च ते विलज्जक यश्चातनोति वृषमात्मनिवेदनं ते सस्वान्यगानि विदुनोति यथा तमूर्खः त्वां निर्गुणाञ्च सगुणाञ्च पुमान् विरक्ते जानाति किञ्चिदपि नो विषयेषु सक्तः ज्ञेया भवत्वमिह मे भवतापहन्त्रीं भक्तिं ददस्व वरदे परिपाहि मां त्वम् ओं श्रीमात्रे नमः ओं श्रीमात्रे नमः ओं श्रीमात्रे नमः दशकं 2 हयग्रीव कथा रणेषु दैत्येषु हतेषु देवाः पुरा प्रकृष्टा सहदातृशर्वाः ययक्षवो यज्ञपतिं विनीताः प्रपेदिरे विष्णुमनन्तवीर्यं दृष्ट्वा च निद्रावचगं प्रबुन्तम् अदिज्य चापाग्रसमर्पितास्यम् आश्चर्यमापुर्विबुधा न कोऽपि प्रबोधयत्तं खलु पापभीत्याम् हरेस्तदानीम् अजसृष्टवम्र्या मुखार्पणा कुञ्चित चापमौर्वीः भग्नादनुश्चाजवमापसद्यः तेनाभवत्सोऽपि निकृत्तकण्ठः कायात् शिरस्तुत्पतितं मुरारेः पश्यत्सु देवेषु पपात सिन्धौ चेतः सुराणां कदने निमग्नं हाहेति शब्दः सुमहानभूच किमत्र कृत्यं पतिते हरौ नः कुर्मः कथं वेति मितो ब्रुवाणान् देवान् विधाताः भवेन्न कार्यम् अकारणं दैवमहो बलीयः ध्यायेत देवीं करुणार्द्रचित्तां ब्रह्माण्डसृष्ट्यादिकहेतुभूतां सर्वाणि कार्याणि विधास्यते नः सा सर्वशक्ता सगुणा गुणा च इत्योचुषः प्रेरणया विधातुः त्वामेव वेदा नुणुवुः सुराश्च दिवि स्थिता देवगणां स्वमात भद्रं भवेद्वो हरिणेदृशेन दैत्यो हयग्रीव इति प्रसिद्धो मयैव दत्तेन वरेण वीरक वेदान्मुनिं शापि हयास्य मात्र वद्यो वृषं पीडयति प्रभावात् दैवेन कृतं हरिशीशमद्य संयोज्यतां वाजिशिरोऽस्य काये ततो हयग्रीवतया मुरारिर्दैत्यं हयग्रीवमरं निकन्ता त्वमेव मुक्त्वा सदयं तिरोदाका त्वष्ट्राकबन्धेष्वशिरो मुरारेः संयोजितं पश्यति देवसङ्गे हयाननः श्रीहरिरुत्थितोऽभूत् दैत्यं हयग्रीवमहन् हयास्यु रणे मुरारिस्त्वदनुग्रहेण सदा जगन्मङ्गलदे त्वदीयाः पतन्तु मे मूर्ध्नि कृपाकटाक्षाः ओं श्रीमात्रे नमः ओं श्रीमात्रे नमः ओं श्रीमात्रे नमः दशकं 3 महाकाळि अवतारं जगत्सु सर्वेषु पुरा विलीनेषु एकार्णवेशेषतनौ प्रसुप्ते हरौ सुरारी मधुकैटभाख्यौ महाबलावप्सु विजह्रतुर्द्वौ समासहस्रं यतचित्तवृत्ति वाग्बीजमन्त्रं वरदे जपन्तौ प्रसादिताय असुरौ भवत्याः स्वच्छन्दमृत्युत्वम् अवापतुस्तौ एकाम्बुदौ तौ तरलोर्मिमाले निमज्जनोन्मज्जन केळिलोलौ यदृच्छया वीक्षितमब्जयोनिं रणोत्सुकावू चतुरिद्धगर्वौ पद्मासनं वीरवरोपभोग्यं न भीरुभोग्यं न वराकभोग्यं मुञ्चेदमद्यैव न यासि चेत्त्वं प्रदर्शयस्वं युधि शौर्यवत्वम् इदं समाकर्ण्य भयात् विरिञ्चः सुषुप्ति निष्पन्दम् अमोघशक्तिं प्रबोधनार्थं हरिमिद्धभक्त्या तुष्टावनैवाचलदम्बुजाक्षः अस्पन्दता त्वस्य कयापि शक्त्या कृतेति मत्वा मतिमान् विरिञ्चः प्रबोधयैनं हरिमेव मुक्त्वा स्तोत्रैर्विचित्रैर्भवती मनौषीत् नुतिप्रसन्नाब्जभवस्य तूर्णं निःसृत्य विष्णु सकलाङ्गतस्त्वं दिवि स्थिता तत्क्षणमेव देवो निद्रा विमुक्तो हरिरुत्थितोऽभूत् अथैष भीतं मधुकैटभाभ्यां
विरिञ्चमालोक्य हरिर्जगाद अलम्बयेनाहमिमौ सुरारी हन्तास्मि शीघ्रं समरेऽत्र पश्य। एवं हरौ वक्तरि तत्र दैत्यौ रणोत्सुकौ प्रापतुरिद्धगर्वौ तयोरविज्ञाय बलं मुरारिः उद्धोत्यतोऽभूत् अजरक्षणार्थं बिभेमि रागादिमहारिपूभ्यो जेतुं यतिष्येऽहमिमान् सुशक्तान् तदर्थशक्तिं मम देहि नित्यं निद्रालसो मा च भवानि मातः। ओं श्रीमात्रे नमः। ओं श्रीमात्रे नमः। ओं श्रीमात्रे नमः। दशकं 4 मधुकैटभवदम्। त्वं तामसी सुप्तरमाधवाङ्गजा श्यामा रुचा मोहनताम्रलोचना एकार्णवे घोररणोत्सुकान् हरिं दैत्यौ च तौ स्मेरमुखी समैक्षताः पश्यत्यजे बाहुरणं मुरारिणा कृत्वा मधुश्रान्तिमवाप सत्वरम् अभ्येत्य युद्धं कुरुते स्म कैटभः श्रान्ते च तस्मिन्न कृताहवं मधुः। एवं मुहुः सङ्गरविश्रमावुभौ पर्यायतो वर्षसहस्रपञ्चकम् ग्लानिं विना चक्रतुरच्युतः क्लमात् विश्रान्तिमिच्छन्नसुरौ जगादतौ श्रान्तेन भीतेन च बालकेन च प्रभुः पुमान्नैव करोति संयुगम् मध्ये रणं द्वौ कृतविश्रमौ युवाम् एकः करोम्येव निरन्तराहवम् ज्ञात्वा हरिं श्रान्तमुभौ विदूरतः सन्तस्ततुर्विश्रमसौख्यवांस्ततः त्वामेव तुष्टाव कृपातरङ्गिनी सर्वेश्वरीं दैत्यजयाय माधवः देवि प्रसीदै शरणे जितोऽस्म्यहं दैत्यद्वयेनाब्जभवं जिगांसुना सर्वं कटाक्षैस्तव साध्यमत्र मां रक्षेति वक्तारमभाषता हरिं युद्धं कुरु त्वं जहितौ मया भृशं सम्मोहितौ वक्रदृशीत्ययं त्वया सञ्चोदितो हृष्टमनामहार्णवे तस्थौ रणायाय यतुश्च दानवौ भूयोऽपि कुर्वन् रणमच्युतो हसन् कामातुरौ ते मुखपद्मदर्शनात् तावाहतुष्टोऽस्म्यतुलौ रणे युवां ददाम्यहं वां वरमेष वाञ्छितं तावू चतुर्विद्धि हरेण याचकौ आवां ददावस्तव वाञ्छितं वरं नासत्यवाचौ स्वयितीरितो हरिः त्वां संस्मरन् शत्रुजिगीषया ब्रवीत् मह्यं वरं यच्छत मध्य मे यतो वद्यौ युवां स्यातमितीरितावुभौ दृष्ट्वा सुलीनं सकलं समूचतुः त्वं सत्यवाङ्नौ जहि निर्जले स्थले अस्त्वेवमित्यादृतवाङ्मुदा हरिः स्फोरौ पृतावुन्नमिते जलोपरि कृत्वा रिणा तच्चिरसि तदाचिनत् स्वच्छन्दमृत्यु तव मायया हतौ द्वेषश्च रागश्च सदा ममाम्बिके दैत्यौ हृदि स्तोत्र विवेकमाधवः आभ्यां करोत्येव रणं जयत्वयं तुभ्यं महाकाळि नमः प्रसीद मे। नमस्ते शरण्ये शिवे सानुकम्पे नमस्ते जगद्व्यापिके विश्वरूपे नमस्ते जगद्वन्द्य पादारविन्दे नमस्ते सदा पाहि मां भद्रकाळी। ओं श्रीमात्रे नमः। ओं श्रीमात्रे नमः। ओं श्रीमात्रे नमः। दशकं 5 सुद्युम्न कथा जाता सुतेळ मनुसप्तमस्य सम्प्रार्थितोनेन मुनिर्वसिष्ठः शम्भो कटाक्षेन सुतां कुमारं चक्रे सकालेन बभूव राजा सुद्युम्न नामा मृगया विहारी गतो हयारूढ इळावृतं सख स्त्रीत्वं पुनः प्राप्य सुतं हिमांशोः वव्रे पतिं पुत्रमसूत चैषा न्यवेदयत् सा गुरवे वसिष्ठाय एषा कदाचिन्निजपुंस्त्वकामं तत्साधनार्थं हरमेव दद्यौ मुनिः प्रसन्नस्तमुवाच शम्भुः इळावृतं मा पुरुषः प्रयाति चेत् सोऽस्त्वबला तदैव एवं मया निश्चितमेव सौम्य गौर्याः प्रसादाय भवान् प्रियो मे न पक्षभेदोऽत्र ममासि गौरी भवांश तृप्तौ भवतां मदीयौ इतः परं तस्य मनोरपत्यं मासं पुमान् स्यात् वनिता च मासम् एवं शिवोक्तेन मनोरपत्यं लब्ध्वा च पुंस्त्वं धरणीं शशास स्त्रीत्वे च कर्म्येषु निनाय कालं जनो न चैनं नृपमभ्यनन्दत्
पुरूरवस्त्यात्मसुतोर्पयित्वा राज्यं विरक्तो वनमेत्यभूपः श्रीनारदात् लब्धनवार्णमन्त्रोः भक्त्या सदद्यौ भवतारिणीं त्वां सिंहादिरूढाम् अरुणाब्जनेत्रां त्वां सुप्रसन्नामभिवीक्ष्य नत्वा स्तुत्वा च भक्त्या स्थिरपुंस्त्वमेष लेभेत सायुज्यमवापचान्ते शौर्यं न वीर्यं न च पौरुषं मे नैवास्ति च स्त्री सहजा तितिक्षा मूढो न जानाम्यशुभं शुभं च देयं त्वया मे शुभमेव मातः पश्यानि मातः प्रवरान् गुरुंस्ते कारुण्यतो मां सुपता नयन्तु सत्सङ्गसम्भावितचित्तवृत्तिः भवानि ते देवि नमः प्रसीद। ओं श्रीमात्रे नमः। ओं श्रीमात्रे नमः। ओं श्रीमात्रे नमः। दशकम् 6 व्यास नारद समागमम् त्वदिच्छया देवि पुलस्त्यवाचा पराशरात् विष्णुपुराणकर्तुः मुनेर्हरिर्लोकहिताय दीपात् यथा प्रदीपो जनि कृष्णनामा वेदं चतुर्धा विदधत्स कृष्णद्वैपायनो व्यास इति प्रसिद्धः वेदान्तसूत्राणि पुराणजालं महीतिहासं च महांश्चकार तपः प्रवृत्तः कळविङ्कपोतं मात्रा ससल्लालितमाश्रमान्ते पश्यन्न धन्याम् अनपत्यतां स्वां सपुत्रभाग्यातिशयं च दद्यौ सत्पुत्रलाभाय तपश्चिकीर्षुः तीव्रं महामेरुसमीपमेत्य आराधनीयः कैति क्षणं स चिन्तातुरो लोकगुरुस्थितोऽभूत् श्रीनारदस्तत्र समागतस्त्वत् कृपाकटाक्षान् कुर्वन् महर्षिः अर्घ्यादिसम्पूजित आसनस्थो व्यासेन पृष्टः प्रहसन्निवाह किं चिन्तया कृष्ण भजस्व देवीं कृपावती वाञ्छितदानदक्षा अहेतुरेषा खलु सर्वहेतुः निरस्तसाम्यातिशया निरीहा सैषा महाशक्तिरिति प्रसिद्धा यदाज्ञया ब्रह्म रमेश रुद्राः ब्रह्माण्ड सर्गस्थिति संहृतिश्च कुर्वन्ति कालेन च ते स्वतन्त्राः यस्यास्य ते शक्तिभिरेव सर्वकर्माणि कुर्वन्ति सुरासुराद्याः मर्त्या मृगाः कृष्णपतत्रिणश्च शक्तेर्विधेयाः कैः विधेयः प्रत्यक्षमुख्यैर्न च सा प्रमाणैः ज्ञेया तपोभिः कठिनैर्व्रतैश्च न वेदशास्त्राध्ययनेन चापि भक्त्यैव जानाति पुमान् महेशीं तामेव भक्त्या सततं भजस्व सर्वार्थदां कृष्ण तवास्तु भद्रम् इत्युचुषि ब्रह्मसुते गते सख व्यासस्तपोर्तं गिरिमारुरोह इहास्मि पर्याकुलचित्तवृत्तिः गुरुं न पश्यामि महत्तमं च सन्मार्गतो मां नय विश्वमातः प्रसीद मे त्वां शरणं व्रजामि। ओं श्रीमात्रे नमः। ओं श्रीमात्रे नमः। ओं श्रीमात्रे नमः। दशकम् 7 शुकोत्पत्ति कृष्णस्य तस्यारणितशुकाख्यः तव प्रसादात् अजनिष्टपुत्रः कृष्टो मुनिर्मङ्गलकर्मचक्रे तत्रादितेया ववृषुः सुमानि केचिज्जगुः केचन वाद्यघोषं चक्रुश्च नाके नृतुस्त्रियश्च वायुर्ववौ स्पर्श सुखः सुगन्धः शुकोद्भवे सर्वजनाः प्रकृष्टाः बालः स सद्यो ववृधे सुचेता बृहस्पतेरात समस्तविद्यः दत्त्वा विनीतो गुरुदक्षिणाञ्च प्रत्यागतो हर्षयति स्म तातं युवानमेकान्ततपः प्रवृत्तं व्यासः कदाचित् शुकमेव मूचे वेदांशशास्त्राणि च वेत्सि पुत्र कृत्वा विवाहं भव सद्गृहस्थः सर्वश्रमाणां कवयो विशिष्टा गृहाश्रमं श्रेष्ठतरं वदन्ति तमाश्रितस्तिष्ठति लोक एष यजस्वदेवान् विधिवत् पितृंश तवास्तु सत्पुत्र ऋणादहं च मुच्येय मां त्वं सुखिनं कुरुष्व पुत्र सुखायात्र परत्र च स्यात् त्वां पुत्र तीव्रैरलभे तपोभिः
किञ्च प्रमातीनि सदेन्द्रियाणि हरन्ति चित्तं प्रसभं नरस्य पश्यन् पिता मे जननीं तपस्वी पराशरोऽपि स्मरमोहितोऽभूत् य आश्रमादाश्रममेति तत्तत् कर्माणि कुर्वन् स सुखी सदा स्यात् गृहाश्रमो नैव च बन्धहेतुः त्वया च धीमन् क्रियतां विवाहः एवं ब्रुवाणोऽपि शुकं विवाहात् असक्तमाज्ञाय पितेव रागी पुराणकर्ता च जगद्गुरुः स माया निमग्नोषु विलोचनोऽभूत् भोगीषु मे निःस्पृहतासु मातः प्रलोभितो मा करवाणि पापं मा बाधतां मां तव देवि मायादिना ते सततं नमस्ते ओं श्रीमात्रे नमः ओं श्रीमात्रे नमः ओं श्रीमात्रे नमः दशकं 8 परमज्ञानोपदेशम् अताः कृष्ण शृणु चिन्तयालं गृहाश्रमस्तेन च बन्धकृत् स्यात् बन्धस्य मुक्तेश मनोहि हेतुः मनोजयार्थं भज विश्वदात्रीं यस्याः प्रसादे सफलं समस्तं यदप्रसादे विफलं समस्तं माहात्म्यमस्या विदितं जगत्सु मया कृतं भागवतं शृणुत्वं विष्णुजगत्येकसमुद्रलीने बालशयानो वटपत्रयेकः स्वबालता हेतुविचारमग्नः शुश्रावकामप्यशरीरिवाचं सनातनं सत्यमहं मदन्यत् सत्यं न च स्यात् अहमेव सर्वम् श्रुत्वेदमुन्मीलितदृष्टिरेष स्मिताननां त्वां जननीं ददर्श चतुर्भुजा शङ्खगदारि पद्मधरा कृपाद्यैः सह शक्तिजालैः स्थिता जलोपर्यमलाम्बरा त्वं प्रहृष्टचित्तं हरिमेव मात किं विस्मयेनाच्युत विस्मृताकं त्वया पराशक्तिमहाप्रभावात् सा निर्गुणा वाङ्मनसोरगम्याः मां सात्विकीं शक्तिमवेहि लक्ष्मीं श्रुतस्त्वया यस्त्वशरीरि शब्दो हितायते देवतया स उक्तः अयं हि सर्वश्रुतिशास्त्रसारो मा विस्मरेमं हृदि रक्षणीयं नातः परं ज्ञेयमवेहि किञ्चित् प्रियोऽसि देव्या शृणु मे वचस्त्वं त्वन्नाभिपद्मा द्रुहिणो भवेत् सः कर्ता जगत्पालय तत्समस्तं ब्रूमद्यतः पद्मभवस्य कोपात् रुद्रो भविष्यन् सकलं हरे च देवीं सदा संस्मरतेस्तु भद्रम् एवं निगद्याशु तिरो ददात हरेरिदं ज्ञानमजस्य लब्धम् अजासुरर्षेश्च ततो ममापि मया त्विदं विस्तरतः सुतोक्तं यत्सूरयो भागवतं वदन्ति देव्या महत्त्वं खलु वर्ण्यतेऽत्र यद्भक्तिमाप्तस्य गृहेण बन्धः यद्भक्तिहीनस्वगृहेऽपि बद्धो राजापि मुक्तो जनको गृहस्थः विदेहराजं तमवाप्य पृष्ट्वा स्वधर्मशङ्काः परिहृत्य धीरः फलेष्वसक्तः कुरु कर्म तेन कर्मक्षयस्य तव भद्रमस्तु श्रुत्वेति सद्यः शुक आश्रमात् स प्रस्थाय वैदेहपुरं समेत्य प्रत्युद्गतः सर्वजनैः नृपाय न्यवेदयत् स्वगमनस्य हेतुं गृहस्थधर्मस्य महत्त्वमस्मात् विज्ञाय धीमान् स शुको निवृत्तः पित्राश्रमं प्राप्य सुतां पितॄणां व्यासेति हृष्टे गृहिणीं चकार उत्पाद्य पुत्रां चतुरः च गृहस्थधर्मान् विधिना चरन् सः प्रदाय चैना मुनये नुहाय बभूव काले कृत सर्वकृत्यः हित्वा श्रमं तातमपीश शैल शृङ्गे तपस्वी सहसोत्पतन्के बभौ सभास्वानिव तद्वियोग खिन्नं शिवो व्यासमसान्त्वयच्च सर्वत्र शङ्काकुलमेव चित्तं ममेह विक्षिप्तमधीरमार्तं कर्तव्यमूढोऽस्मि सदा शिवे मां धीरं कुरु त्वं वरदे नमस्ते ओं श्रीमात्रे नमः ओं श्रीमात्रे नमः ओं श्रीमात्रे नमः दशकं 9 भुवनेश्वरी दर्शनम् एकार्णवेऽस्मिन् जगति प्रलीने दैत्यौ हरिर्ब्रह्मवदोद्यतौ तौ जगानदेवी त्वदनुग्रहेण त्वदिच्छयैवागमदत्र रुद्रः एको विमानस्तरसागतं कात् त्रिमूर्त्यविज्ञातगतिस्त्वदीयः त्वत्प्रेरिता आरुरुकुस्तमेते सचोत्पतन् व्योम्नि चचार शीघ्रम्
वैमानिकाशोद्गतयः स शक्रम् दिवं स पद्मोद्भव सत्यलोकम् स रुद्रकैलासममी स विष्णु वैकुण्ठमप्युत्पुलका अपश्यन् अदृष्टपूर्वानितरां श्रीमूर्तीन् स्थानानि तेषामपि दृष्टवन्तः त्रिमूर्तयस्ते च विमोहमापुः प्राप्तो विमानश्च सुधा समुद्रम् त्वद्भ्रूलतालोलतरङ्गमालम् त्वदीयमन्दस्मितचारुपेणम् त्वन्मञ्जुमञ्जीरमृदुस्वनाड्यम् त्वत्पादयुग्मोपम सौख्यदञ्च तन्मध्यतस्ते ददृशुर्विचित्र प्राकारणानादृळता परीतम् स्थानम् मणिद्वीपमदृष्टपूर्वम् क्रमात् शिवे त्वाञ्च सखी समेताम् ॐ बालरविद्युतिमिन्दुकिरीटां तुङ्गकुचां नयनत्रययुक्तां स्मेरमुखीं वरदाङ्कुशपाशाभीतिकरां प्रभजे भुवनेशीं ज्ञात्वा द्रुतं त्वां हरिराहदात्तः त्रिनेत्रधन्या वयमद्य नूनं सुधा समुद्रोऽयमनल्पपुण्यैः प्राप्य जगन्मातृनिवासभूमिः सादृश्यते रागिजनैरदृश्या मञ्चे निषन्ना बहुशक्तियुक्ता एषैव दृक् सर्वमिदं च दृश्यम् अहेतुरेषा खलु सर्वहेतुः बालशयानो वटपत्र एका नवे पश्यमिमां स्मितास्यां ययैव मात्रा परिलालितोऽहम् येनां समस्तार्तिहरां व्रजेम रुद्या महेद्वारि यदि स्तुवामः तत्र स्थिता एव वयं महेशीम् इत्यच्युतेनाभिहिते विमानः त्वद्गोपुरद्वारमवापदेवि आयाम्यकं चित्तनिरोधरूप विमानतस्ते पदमद्वितीयं न केनचिद्रुद्धगतो भवानि त्वामेव मातः शरणं व्रजामि ओम श्रीमात्रे नमः ओम श्रीमात्रे नमः ओम श्रीमात्रे नमः दशकं 10 शक्ति प्रदानं ततो विमानादज विष्णुरुद्राः त्वद्गोपुरद्वारे वरुह्य सद्यः श्रियः कृता देवि तवेच्छयैव सविस्मया स्वन्निकटं समीयुः कृतप्रणामास्तव पादयुग्मनकेषु विश्वं प्रतिबिम्बितन्ते विलोक्य चाश्चर्यममोघवाग्भिः पृथक् पृथक् तुष्टुपुरम्बिके त्वां नुतिप्रसन्ना निजसर्गशक्तिं महासरस्वत्यभिधामजाय रक्षार्थशक्तिं हरये महालक्ष्मीम् आख्याञ्चलीला निरते ददात गौरी महाकाल्यभिधाञ्च दत्त्वा संहारशक्तिं गिरिशाय मातः नवाक्षरं मन्त्रमुदीरयन्ति बद्धाञ्जलिं स्थान् स्मितपूर्वमात ब्रह्मन् हरे रुद्रमदीय शक्तित्रयेन दत्तेन सुखं भवन्तः ब्रह्माण्ड सर्गस्थिति संहृतिश्च कुर्वन्तु मे शासनया विनीताः मान्या भवद्भिः खलु शक्तयो मे स्याशक्तिहीनं सकलं विनिन्द्यम् स्मरेत मां सन्ततमेव मुक्त्वा प्रस्थापयामासित तां श्रीमूर्तीन् नत्वा त्रयस्ते भवतीं निवृत्ताः पुंस्त्वं गता आरुरुहुर्विमानम् सद्यस्तिरोदा ससुधा समुद्रो द्वीपो विमानश्च तिरो बभूवुः एका नवे पङ्कज सन्निधौ च हतासुरेते खलु तस्तिवांसः दृष्टं नु सत्यं किमु बुद्धिमोहः स्वप्नो नु किं वेति च न व्यजानन् ततस्त्रयस्ते खलु सत्यलोक वैकुण्ठकैलासकृतादिवासाः ब्रह्माण्ड सृष्ट्यादिषु दत्तचित्ताः त्वां सर्वशक्तां भजन्त देवी सुधा समुद्रं तरलोर्मिमालं तानं मणिद्वीपमनोपमन्ते मञ्चे निषन्नां भवतीं च चित्ते पश्यानि ते देवि नमः प्रसीद ओम श्रीमात्रे नमः ओम श्रीमात्रे नमः ओम श्रीमात्रे नमः।